मम नाम किरणः, अहं शिक्षकः। अहं शिक्षकः, वयं शिक्षकाः। वयं शिक्षकाः। अहं वैद्यः, अहं वैद्यः, वयं वयं वैद्याः, वयं वैद्याः। अहं वैद्या, वयं वैद्याः। हम्म? अहं शिक्षकः, अहं शिक्षकः। वयं शिक्षकाः। उत्तमं, वयं शिक्षकाः। अहं चालकः। वयं चालकाः। उत्तमम्। अहं बालिका। वयं बालिकाः। उत्तमम्। अहं पाचिका। वयं पाचिकाः। सम्यक्। अहम् आरक्षकः, अहम् आरक्षकः। वयं आरक्षकाः। अहं, वयं, ह? अहं वदतु, अहं, अहं वयं, वयं अहं, अहं वयं। वयं वाक्यं वदति वा? वयं। ह, अहं छात्रा। वयं छात्राः। उत्तमम्। अहं देशभक्ता। उत्तमम्। वयं देशभक्ताः। सम्यक्। अहं शिक्षिका। हम्म, वयं शिक्षिकाः। उत्तमम्। अहं छात्रा। वयं छात्राः। उत्तमम्। अहं वैद्या। हम्म, वयं वैद्याः। उत्तमम्। अहं शिक्षकः, अहं शिक्षकः, वयं शिक्षकाः। भवती का? अहं छात्रा। प्रश्नः। भवान् कः? आ, अहं बालकः, अहं बालकः। भवान् गायकः, भवान् गायकः। भवन्तः गायकाः, भवन्तः गायकाः। भवान् चालकः, भवान् चालकः। भवन्तः चालकाः, भवन्तः चालकाः। भवान् शिक्षकः। भवन्तः शिक्षकाः। उत्तमम्। भवान् क्रीडाकारः। भवन्तः क्रीडाकाराः। उत्तमम्। भवान् कृषिकः। भवन्तः कृषिकाः। उत्तमम्। भवती का? भवती का? अहं महिला। उत्तमम्। भवत्यः, भवत्यः महिलाः, भवत्यः महिलाः। भवती बालिका। भवत्यः बालिकाः। उत्तमम्। भवती नर्तकी। भवत्यः नर्तक्यः। उत्तमम्। भवती गृहिणी। भवत्यः गृहिण्यः। उत्तमम्। भवती सेविका। भवत्यः सेविकाः। उत्तमम्। भवती आरक्षिका। भवत्यः आरक्षिकाः। भवान् शिक्षकः। भव भवन्तः शिक्षकाः। उत्तमम्। अहं भारतीयः। वयं भारतीयाः। अहं संस्कृतछात्रः। वयं संस्कृतछात्राः। भवान् देशभक्तः।
भवन्तः देशभक्ताः भवती देशभक्ता भवत्यः देशभक्ताः अहम् अहं देशभक्तः वयं देशभक्ताः समीचीनं गुड् वदतु सः सः ते ते सा सा ताः ताः तत् तत् तानि तानि कः कः के के का का काः काः किं किं कानि कानि एषः एषः एते एते एषा एषा एताः एताः एतत् एतत् एतानि एतानि अहं अहं वयं वयं भवान् भवान् भवन्तः भवन्तः भवती भवती भवत्यः भवत्यः सः ते सा ताः तत् तानि एषः एते एषा एताः एतत् एतानि कः के का का काः किं कानि उत्तमम् अहं अहं वयं समीचीनं भवान् भवन्तः उत्तमं भवती भवत्यः समीचीनं सम्यक्